मधुस्नानं समर्पयामि। मधुस्नानान्तरेण शुद्धोदकस्नानं ॐ द्रुपदादिव मुमुचानः स्विन्नः स्नातो मलादिवः भूतं पवित्रेण वाज्यमापः सुन्धन्तु मनसः। नीराजनं समर्पयामि। हविः प्रजननं मे असुरसवीरगो सर्वगणतु स्वस्तये आत्मसनि प्रजा सनि पशुसनि लोकसनि भयसनि अग्निः प्रजां बहुलां मे करोत्पन्नं पयोरेतो अस्मात् सुधत अपागुरसमुर्वयसगो शूद्रे सन्तगो समाहितम् अपागुरसस्य जोरसस्तम्भो गृह्णाम्युत्तममुपयामग्रहीतो शीद्राय त्वाजुष्टं गृह्णामि कृते जोनिरेन्द्राय त्वाजुष्टतमम् शर्करा स्नानान्तरेण शुद्धोदकस्नानं ॐ इमं मे वरुणश्रुधि हवमध्या च मृडया त्वामवस्युराचके। ॐ चन्द्रमा देवता वसवो देवता रुद्रा देवता विद्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता ऊर्ज मे सूर्यता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सघृश्च मे सपीतिश्च मे ऋखिश्च मे वृष्टिश्च मे जैत्रं च औद्भिद्यं च मे येन कल्पन्तां मां मृतपञ्चामृतेन स्नानान्तरेण शुद्धोदकस्नानं शुद्ध आचमनीयं जलं समर्पयामि। तस्मारङ्गमामभोजसचयाय जिन्वथ आपूजन यथा चञ्चः। हविः प्रजननं मे असुरसवीरगो सर्वगणगो स्वस्तये आत्मसनि प्रजा सनि पशुसनि लोकसन्न भयसनि अग्निः प्रजां बहुलां मे करोत्पन्नं पयोरेतो अस्मात् सुधत ते अग्मुषुः प्रचतां परुखा परुः गन्धस्ते सोममवतु मदा यरसो अच्युतः गन्धर्वस्वा विश्वावसुः परिदधातु विश्वस्यारिष्टे यजमानस्य परिधिरस्य क्रीडयीडिताः मित्रा वरुणो तोत्तरतः परिधतां ध्रुवेण धर्मणा विश्वस्यारिष्टे यजमानस्य परिधिरस्य क्रीडयीडिताः। परिवर्तन स्नानान्तरेण शुद्धोदकस्नानं शुद्ध आचमनीयं जलं समर्पयामि। गन्धर्वा स्वामिन्द्र स्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्स्मादमुच्यत गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ईश्वरीं सर्वभूतानां कामिहोपभये श्रिया। गन्धजलेन स्नानं समर्पयामि। शुद्धोदकस्नानं ओमापोहिष्ठामयो भुवस्थान ऊर्जे दधातन महीरणाय चक्षसे। शुद्धजलाचमनीयं समर्पयामि। ओखदीः प्रतिमोदर्भं कुक्ववतीः प्रसूवरीः अस्वा इव सजद्वरीर्वीरुधः पारैष्णवः जाओखदीः पूर्वा जाता देवेभ्यः श्रीयुगं पुरामन ऐनु बभ्रूणामहको सतन्धामानि सप्त च। सर्वोश्री स्नानान्ते शुद्धोदकस्नानं शुद्ध आचमनीयं जलं समर्पयामि। ओखदीः प्रतिमोदध्वं कुक्ववतीः प्रसूवरीः अस्वा इव सजद्वरीर्वीरुधः पारैष्णवः। सर्वोपदेशानं
समर्पयामि स्नानार्थे शुद्धोदकस्नानं समर्पयामि शुद्धाचमन्यं समर्पयामि मृत्तिकाजलस्नानं ॐ श्योना पृथिवीनो भवानिक्षरानिवेशनि यच्छानाः सर्वसप्रथाः समर्पयामि स्नानान्तरेण शुद्धोदकस्नानं शुद्धजलाचमन्यं समर्पयामि ॐ वरुणस्योत्तम्भनमसि वरुणस्यास्तम्भसदनितो वरुणस्य ऋतसदन्यसि वरुणस्य ऋतसदनमसि वरुणस्य ऋतसदनमासीद भूर्भुवस्वः पुनः केशरयुक्तजलस्नानम् ॐ ओखदीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सजर्वरीर्वीरुधः पारैष्णवः गन्धर्वस्वा विश्वा वसुः परिदधातु विश्वस्यारिष्टे यजमानस्य परिधीरशनि ईडितः शुद्धोदकस्नानं समर्पयामि शुद्धाचमन्यं समर्पयामि भूर्भुवः स्वः सुगन्धितैलस्नानार्थे प्रार्थनां निवेदयामि ॐ त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनां मृत्योर्मुक्षीयामामृतात् त्र्यम्बकं जजामहे सुगन्धिं पतिवेदनम् उर्वारुकमिव बन्धनार्धितो मुक्षीयमामुतः महालक्ष्मी नमः सुगन्धिद्रव्येण स्नानं समर्पयामि सुगन्धिद्रव्येण स्नानान्तरेण शुद्धोदकस्नानं शुद्धजलाचमन्यं समर्पयामि पुनः ॐ ओखदीः प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अश्वा इव सज्वरीर्वीरुधः पारैष्णवः समर्पयामि जा ओखदीः पूर्वाजाता देवेर्श्रीयुगं पुरामहैव करुणाः पूर्णतन्धामानि रक्षता
पात्र बनाओ